नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। भवतु अस्माकं द्वितीयपादे अधिकरणद्वयं जातं खलु। तृतीयम् अधिकरणं वक्तव्यम्, आचार्य। अध्यक्षाधिकरणं। भवतु। एवं सोऽध्यक्षे तदुपगमादिभ्यः। भवतु। दृश्यते खलु, वीडियो सम्यगेव अस्ति। भवतु। इदानीं आं सम्यक् अस्ति। इदानीं किमस्ति, एतावत्पर्यन्तं वाङ्मनसि सम्पद्यते मनः प्राणे इत्येतादिषु तत्र स्वरूपतः लयः नाभिप्रेतः, अपि तु तत्तद्वृत्तीनामेव लयः। वृत्तीनां लयः इत्युक्तौ इदानीं वाङ्मनसि सम्पद्यते इत्यत्र मनोवृत्तौ विद्यमानायामेव वाग्वृत्तेः उपरमः भवति। एवमेव मनो तदनन्तरं वाङ्मनसि सम्पद्यते मनः प्राणे, नाम प्राणवृत्तौ विद्यमानायामेव मनोवृत्तेः उपरमो भवति इत्येव अभिप्रेतम् इति अधिकरणद्वये निरूपितम्। कुतः इत्युक्तौ वाङ्मनसि सम्पद्यते स्वरूपतः तस्य लयो भवति इति वक्तव्यं चेत् ततः उत्पन्नं मनः, नाम वाक् प्राणसकाशात्, प्राणात् मनः उत्पन्नम् इति वक्तव्यं। किन्तु तथा नास्ति। अतः मनसः स्वरूपेण प्राणे लयः वक्तुं न शक्यते इति तत्र सिद्धान्तः कृतः। इदानीं तद्विषयमादाय इदानीं पुनः विचारः क्रियते। स्थितमेतत् यस्य यतः नोत्पत्तिः तस्य तस्मिन् वृत्तिप्रलयः न स्वरूपप्रलयः। वाक्यम् अवगतं खलु। यस्य यतः नोत्पत्तिः, यस्य सकाशात् उत्पत्तिर्नास्ति, तस्य तस्मिन् वृत्तिप्रलयमात्रं न तु स्वरूपप्रलयः इति स्थितम्। इदमिदानीं प्राणस्तेजसि इत्यत्र चिन्त्यते। किं यथा श्रुति प्राणस्य तेजस्येव मृत्युपसंहारः, किं वा देहेन्द्रियपञ्जराध्यक्षे जीवे इति। इदानीं किञ्चित् तत्र व्यत्यासः आगतः पश्यतु। मनः प्राणे प्राणस्तेजसि, प्राणस्तेजसि इत्यत्र पूर्वोक्तरीत्या प्राणवृत्तेः तेजसि लयः इति वा, अथवा सर्वाध्यक्षः यः जीवः वर्तते तस्मिन् देहस्वामिनि प्राणस्य लयः स्वरूपतः लयः इत्यभिप्रेतो वा इति। तत्र श्रुतेः अनतिशङ्क्यत्वात् प्राणस्य तेजस्येव सम्पत्तिः स्यात् अश्रुतकल्पनायाः अन्याय्यत्वात्। पूर्वमपि अधिकरणद्वये पूर्वपक्षे एवमेव उक्तवान् खलु। किमिति, यथा श्रुतार्थस्य ग्रहणम् उचितम् अर्थान्तरकल्पनायाम् कल्पनायाः अन्याय्यत्वात्। एवञ्च यथा श्रुतार्थत्वात् प्राणस्य तेजसि, नाम तेजः पदार्थे लयः इत्येव तत्र वक्तव्यम्। यथाश्रुतार्थस्य उचितत्वात् इत्येवं प्राप्ते तत्र किमस्ति पठतु एकवारं, तदनन्तरम् इत्येवं प्राप्ते अनन्तरं पुस्तकमस्ति वा तत्र?
आं महोदय अस्ति। एकवारं पठतु इत्येवं प्राप्ते अनन्तरं किमस्ति अत्र दोषः अस्ति। इत्येवं प्राप्ते हम्म। आदौ अस्ति स्थितम् एतत् यस्य यतः न उत्पत्ति तस्य तस्मिन् तत्सर्वं वृत्तिप्रलयः। तत्र इदानीम् इदमिदानीं प्राणः तेजसी इति अत्र चिन्त्यते। हा, किं यथा श्रुतिः प्राणस्य तेजसी एव वृत्त्युपसंहारः किं वा देहेन्द्रिय पञ्जराध्यक्षे जीवे इति। हम्म। भवतु तत्र श्रुति तत्सर्वं भवतु। आ, तत्र श्रुतेः अनतिशङ्क्यत्वात् प्राणस्य तेजस्येव सम्पत्तिः स्यात् आम् अश्रुतकल्पनायाः अन्याय्यत्वात् इत्येवं प्राप्ते तदनन्तरं प्रतिपाद्यते। प्रतिपाद्यते इति सम्यक् अत्र दोषः वर्तते प्रतिपदीति प्रतिपाद्यते सः अध्यक्षे इति सम्यक् इत्येवं प्राप्ते प्रतिपाद्यते किं प्रतिपाद्यते सोऽध्यक्षे तदुपगमादिभ्यः सः नाम सः प्राणः अध्यक्षे देहेन्द्रिय पञ्जराध्यक्षे जीवे सम्पद्यते सः प्रकृतः प्राणः अध्यक्षे अविद्या कामकर्म पूर्व प्रज्ञोपाधिके विज्ञानात्मनि अवतिष्ठते तत्प्रधाना प्राणवृत्तिर्भवति इत्यर्थः। इदानीं प्राणवृत्तिः तत्प्रधाना भवति नाम तत्र लयः इत्युक्तौ कः अभिप्रायः इत्युक्तौ एतावत् पर्यन्तं प्राणस्य वृत्तिः कथम् आसीत् एवम् उच्छ्वासनिश्वासादिरूपेण आसीत् उच्छ्वासनिश्वासादिरूपेण वर्तमानः अयं प्राणः इदानीं जीवप्रधानो भवति नाम जीवेन सह लग्नो भवति इत्यभिप्रायः नाम उच्छ्वासनिश्वासादि कार्यं सर्वं त्यक्त्वा बाह्यं कार्यं सर्वं त्यक्त्वा जीवप्रधानं सद् अवतिष्ठते इत्यभिप्रायः। तदेव पश्यतु अध्यक्षे अविद्या कामकर्म पूर्वप्रज्ञोपाधिके विज्ञानात्मनि अवतिष्ठते तत्प्रधाना प्राणवृत्तिर्भवति इत्यर्थः। कुतः तदुपगमादिभ्यः एवमेव एवमेव आत्मानम् अन्तकाले सर्वे प्राणा अभिसमायन्ति यत्र इतदूर्ध्वोच्छ्वासी भवति। इदानीं तत्र श्रुतिरेवं वर्तते अन्तकाले अमुम् आत्मानं सर्वे प्राणाः अभिसमायन्ति सर्वे प्राणाः इत्यनेन वस्तुतः प्राणशब्दः यदि एकवचने श्रूयते तदा मुख्यः प्राणः उच्छ्वासनिश्वासादि स्वरूपः यः प्राणः वर्तते सः ग्राह्यः। यदा तु प्राणशब्दः बहुवचने श्रूयते तदा प्राणशब्देन इन्द्रियाणि ग्राह्यानि इति पूर्वं एकस्मिन् अधिकरणे निर्णयः कृतः भवतु। एवञ्च प्रकृते किमस्ति सर्वे प्राणाः इत्युक्तम् इन्द्रियाणि इति किन्तु इन्द्रियैः सह अयं प्राणोऽपि गृह्यते प्रकरणात्। एवञ्च सर्वे प्राणाः मुख्यप्राणेन सह सर्वाण्यपि इन्द्रियाणि अभिसमायन्ति आत्मानमेव अन्तकाले अभिसमायन्ति नाम स्वस्वक्रियां सर्वां त्यक्त्वा आत्मानमेव आगच्छन्ति इति। यत्र एतत् ऊर्ध्वोच्छ्वासी भवति ऊर्ध्वोच्छ्वासी इत्युक्तौ ऊर्ध्वं ब्रह्मरन्ध्रात् बहिरागच्छति उत्क्रामति इति। इति हि श्रुत्यन्तरम् अध्यक्षोपगामिनः सर्वान् प्राणान् अविशेषेण दर्शयति अविशेषेण सर्वान् प्राणान् आत्मगामिनः दर्शयन्ति। भवतु अत्र किं सञ्जातं मुख्यः प्राण एव नास्ति इन्द्रियाण्यपि एनमेव आगच्छन्ति नाम आत्मन्येव लयं प्राप्नुवन्ति इत्यभिप्रायः। विशेषेण च तमुत्क्रामन्तं प्राणोनुत्क्रामति इति पञ्चवृत्तेः प्राणस्य अध्यक्षानुगामितां दर्शयति। कदाचित् शङ्का स्यात् सर्वे प्राणाः इत्यत्र बहुवचनबलात् केवलम् इन्द्रियाणामेव ग्रहणम् इति स्यात् अतः तदुपोद्बलकतया श्रुत्यन्तरमपि उच्यते तमुत्क्रामन्तं प्राणोनुत्क्रामति इति पञ्चवृत्तेः प्राणस्य एकवचननिर्दिष्टस्य अत्र ग्रहणम्। एवञ्च आत्मगामित्वम् अत्र श्रूयते पंचवृत्तेः प्राणस्य अध्यक्षानुगामितां दर्शयति तदनुवृत्तिताञ्च इतरेषां प्राणानां प्राणमनूत्क्रामन्तं सर्वे प्राणा अनूत्क्रामन्ति। प्राणः यदा आत्मानम् अनुगच्छति तदा
तमनुगच्छन्ति सर्वे इतरे प्राणाः इति। सविज्ञानो भवति इति च अध्यक्षस्य अन्तविज्ञानवत्व प्रदर्शनेन तस्मिन् तस्मिन् आ, अपीतकरणग्रामस्य प्राणस्य अवस्थानं गमयति। भवतु इदानीं सविज्ञानो भवति इति वर्तते। सविज्ञानो भवति इत्युक्तौ तत्र पूर्वं एकः विचारः आगतः, तृणजलूकादृष्टान्तेन उक्तः। नाम तृणानाम् उपरि जलूका इति कीटविशेषः एकः भवति। सः किं करोति इत्युक्तौ एकत्र पर्णे विद्यमानः सः कीटविशेषः अग्रिमं पर्णं स्पृशन्नेव पूर्वतनं पर्णं त्यजति। पूर्वतनं पर्णं त्यक्त्वा अनन्तरम् उत्तरं गृह्णाति इति नास्ति, उत्तरं गृह्णन्नेव पूर्वं पर्णं त्यजति। एवमेव जीवोऽपि उत्तरं शरीरं भाविशरीरं बुद्ध्या गृहीत्वा तदनन्तरमेव अमुं शरीरं त्यजति इति तत्र एकस्मिन् अधिकरणे निर्दिष्टं तृणजलूकदृष्टान्तेन। तत्रैव इयं श्रुतिः वर्तते, सविज्ञानो भवति। यदा अयं मृतो भवति मरणकाले सविज्ञानः विज्ञानेन सह भवति, नाम भाविशरीरविषयकं ज्ञानं तस्य भवति इति वर्तते। यदि विज्ञानं वर्तते चेत् प्राणोऽपि वर्तते इति वक्तव्यं। प्राणः नास्ति चेत् विज्ञानं वक्तुं न शक्यते खलु। एवञ्च तेन अयं प्राणेन सह भवति इति तु अवश्यं वक्तव्यं भवति। सविज्ञानो भवति इति च अध्यक्षस्य अन्तविज्ञानवत्वप्रदर्शनेन तस्मिन् अपीतकरणग्रामस्य प्राणस्य अवस्थानं दर्शयति। आपीतं करणग्रामं येन प्राणेन, नाम सर्वमपि प्राणे लीनं तस्य प्राणस्य अवस्थानं तद्वशादेव अन्तिमं विज्ञानम् इति। ननु प्राणस्तेजसी इति श्रूयते, कथं प्राणः अध्यक्षे इति अधिकावापः क्रियते। सत्यं खलु। इदानीं प्राणस्तेजसी इति वर्तते। इदानीम् इतः पूर्वं तु मनः प्राणे इत्यत्र मनोवृत्तेः प्राणे इति तत्र वृत्तिवृत्तिमतोरभेदात् तत्र लक्षणा स्वीकृता भवतु। यथा गोभिश्रीणीतमत्सरं नाम इत्यत्र गोभिः इत्यनेन गोविकारैः अद्भिः नाम क्षीरैः, नाम गोशब्देन क्षीरग्रहणं यथा, तथा मनःशब्देन मनोविकारस्य मनोवृत्तेः ग्रहणम् इति उक्तं भवतु नाम। किन्तु प्रकृते प्राणस्तेजसी इत्यत्र तेजशब्दस्य स्थाने अध्यक्षः जीवः कथं ग्रहीतुं शक्यते? तत्र वृत्तिवृत्तिमतोरभेदः इति वक्तुं न शक्यते खलु। निश्चयेन नैष दोषः। अध्यक्षप्रधानत्वात् उत्क्रमणादिव्यवहारस्य श्रुत्यन्तर्गतस्यापि च विशेषस्य अपेक्षणीयत्वात्। एवञ्च अत्र किं कर्तव्यम्? अत्र तेजशब्दः श्रूयते। यदि तेजशब्दः भूतविषयकः स्यात्, नाम तत्र पृथिवी अप् तेजः इत्यत्र पञ्चभूतेषु विद्यमानं तेजः यदि गृह्यते, तर्हि प्राणस्य तेजसि लयः यदि उच्यते, तर्हि तमुत्क्रामन्तं प्राणोनुत्क्रामति इत्यादीनां श्रुतीनां निरर्थकत्वापत्तिः। अतः श्रुत्यन्तरानुग्रहवशात् किञ्च अयं व्यापकः जीवः निरुपाधिकः सन् लोकान्तरं गच्छति इति वक्तुं न शक्यते। प्राणोपाधिकः सन्नेव लोकान्तरं गच्छति इति वक्तव्यं खलु। इदानीं व्यापकस्य आकाशस्य गमनं न सम्भवति। घटोपाधिविशिष्टस्य नीयमाने घटे यथा इतिवत् घटोपहितस्य आकाशस्य गमनं स्याद् वक्तुं। तथैव व्यापकस्य जीवस्य स्वतः व्यापकस्य जीवस्य गमनासम्भवात् प्राणोपाधिकस्यैव गमनं वक्तव्यम्। एवञ्च युक्तिः अत्र अनुगृह्णाति, श्रुत्यन्तरस्यापि अत्र अन्वयः वर्तते। अतः श्रुत्यन्तरानुसारेण तेजशब्दस्य चैतन्यार्थकत्वं स्वीकृत्य सर्वाध्यक्षः सर्वसाक्षी जीवः इति वक्तव्यं। तत्र अस्ति खलु, नाम तेजशब्दः चैतन्ये ज्ञाने प्रयुज्यमानः दृश्यते बहुत्र। एवञ्च चैतन्यशब्देन तत्र तेजशब्देन चैतन्यस्वरूपः जीवः ग्राह्यः।
एवञ्च देहादि पञ्जराध्यक्षः नाम साक्षी जीवः यः वर्तते तस्मिन् जीवे प्राणस्य लयः लयो नाम तत्प्रधानत्वम् इत्येव वक्तव्यम्। अतएव अध्यक्षप्रधानत्वाद् उत्क्रमणादिव्यवहारस्य श्रुत्यन्तरगतस्यापि च विशेषस्य अपेक्षणीयत्वात् श्रुत्यन्तरोक्तस्य विशेषस्य अपेक्षणीयत्वात् अध्यक्षप्रधानत्वात् उत्क्रमणादिव्यवहारस्य अध्यक्षः भवेत् खलु। अतः अत्र मनः प्राणे प्राणस्तेजसि तेजः परस्यां देवतायाम् इत्यत्र यदि तत्र क्रमे जीवः एव यदि नागच्छति तर्हि उत्क्रमणम् उक्तं न स्यात्। तत्र किमुक्तं प्रथमतः वाङ् मनसि सम्पद्यते मनः प्राणे प्राणस्तेजसि तेजः परस्यां देवतायाम् इति वर्तते। तत्र वागीन्द्रियस्य मनसि लयः मनसः प्राणे लयः प्राणस्य तेजोभूते लयः तेजोभूतस्य परदेवतायां ब्रह्मणि लयः इत्युक्तौ तत्र जीवस्य प्रसक्तिरेव नागता। जीवस्य प्रसक्तिरेव नागता चेत् इदानीम् उत्क्रमणं तत्र वक्तुं कथं शक्यते। उत्क्रमणं नाम जीवस्यैव जीवप्रधानम् उत्क्रमणम्। अतः मनः प्राणे प्राणस्तेजसि इत्यत्र तेजशब्देन जीवः अवश्यं वक्तव्यः अध्यक्षप्रधानत्वात् उत्क्रमणादिव्यवहारस्य श्रुत्यन्तर्गतस्यापि च विशेषस्य अपेक्षणीयत्वात्। कथं तर्हि प्राणस्तेजसि इति श्रुतिः इत्यतः आह भूतेषु तच्छ्रुतेः। भवतु इदानीम् अस्माभिः चिन्तितं खलु तेजशब्दस्य जीवे कथं लक्षणा इति विषयः अत्र विचार्यते। सः भूतेषु तच्छ्रुतेः सः प्राणसम्पृक्तः अध्यक्षः तेजस्सहचरितेषु भूतेषु देहबीजभूतेषु सूक्ष्मेषु अवतिष्ठते इत्यवगन्तव्यम्। अत्र इतोपि सम्यक् आगच्छति। अस्माभिः तेजशब्दस्य चैतन्यमुखेन लक्षणा इत्युक्तं तदपेक्षया इदं सम्यक् भवति। इदानीं मरणकाले जीवः कथं भवति इत्युक्तौ तत्र अत्रैव पूर्वं तृतीयाध्यायस्य तृतीयपादे वा द्वितीयपादे तत्र अयं विचारः आगतः। किमिति अयं जीवः मरणकाले कैः पदार्थैः सह देहान्तरं प्राप्नोति इति। तत्र प्राधान्येन इदं भवति नाम पञ्चप्राणमनोबुद्धि देहेन्द्रिय समन्वितम् इति वर्तते खलु। नाम पञ्चप्राणाः एवं पञ्चज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि पञ्चवायवः बुद्धिः मनः इत्यादिकं सर्वं जीवेन सह गच्छति। तदुपाधिकः सन् जीवः गच्छति। किन्तु तावता अलं न भवति। तत्र अविद्याकामकर्मणाम् एवं प्राधान्येन पञ्चभूतानां पञ्चसूक्ष्मभूतानामपि सूक्ष्मदेहे अवस्थानम् अङ्गीकर्तव्यं। नाम यदा जीवः पूर्वशरीरं त्यक्त्वा शरीरान्तरं गच्छति तदा तस्मिन् काले पञ्चसूक्ष्मभूतैरपि मिलित्वा गच्छति। तत्र रंहति भवतु सूत्रं विस्मृतं। तत्र तृतीयाध्यायस्य द्वितीयपादे क्वचिदस्ति भवतु। तत्र किमस्ति अयं देहान्तरोत्पत्त्यर्थं पञ्चभूतानि यान्यपेक्षन्ते तेषां सूक्ष्मावस्था बीजरूपावस्था जीवेन सह वर्तते देहात् देहान्तर गमनकाले। तदेव अत्र वदति पश्यतु। सः प्राणसम्पृक्तः अध्यक्षः जीवः तेजस्सहचरितेषु भूतेषु देहबीजभूतेषु सूक्ष्मेषु अवतिष्ठते। नूतनदेहस्य बीजभूताः ये पञ्चभूतपदार्थाः तेषु सूक्ष्मेषु अवतिष्ठते जीवः इत्यवगन्तव्यम्। अयं विषयः अवगतः। नाम प्राणसम्पृक्तः जीवः कुत्र अवतिष्ठते इत्युक्तौ नूतनदेहबीजभूतेषु पञ्चभूतपदार्थेषु सूक्ष्मेषु अवतिष्ठते। एवञ्च सूक्ष्मभूतानि पञ्चसूक्ष्मभूतानि उत्तरदेहारम्भकाणि जीवेन सह देहात् देहान्तरं गच्छन्ति इति
पूर्वं निर्णयः कृतः खलु तद्विषये अत्र उच्यते। अयं विषयः अवगतः? आम् महोदय। भूताः इति पञ्चसूक्ष्मभूतानि। एवञ्च अत्र अन्ततो गत्वा अन्वयः कथम् आगच्छति? प्राणस्तेजसि इत्युक्तौ प्राणो नाम प्राणसम्पृक्तः अध्यक्षः, अध्यक्षो नाम जीवः, प्राणोपाधिकः जीवः तेजसि इत्युक्तौ तेजः प्रधानेषु पञ्चसूक्ष्मभूतेषु अवतिष्ठते इत्यर्थः आगच्छति। पूर्वं किमुक्तं? प्राणस्य अध्यक्षे लयः इत्युक्तं, किन्तु अत्र किमुच्यते? प्राणस्तेजसि इति वक्तुं प्राणोपाधिकः जीवः तेजः प्रधानेषु पञ्चसूक्ष्मभूतेषु अवतिष्ठते इति। तत्र किञ्चिदिव सूक्ष्म भेदः अस्ति पूर्वसूत्रापेक्षया अस्य सूत्रस्य। तत्र योजना अपि कर्तव्या। अत्र प्रथमतः एकवारं पठामः। सः प्राणसम्पृक्तः अध्यक्षः तेजस्सहचरितेषु पञ्चभूतेषु तेजस्सहचरितेषु भूतेषु देहबीजभूतेषु सूक्ष्मेषु अवतिष्ठते इत्यवगन्तव्यं। प्राणस्तेजसि इति श्रुतेः। ननु च इयं श्रुतिः प्राणस्य तेजसि स्थितिं दर्शयति, न प्राणसम्पृक्तस्य अध्यक्षस्य। अस्ति खलु, प्राणस्तेजसि इति वर्तते, प्राणसम्पृक्तस्य अध्यक्षस्य तेजसि इति न वदति श्रुतिः। इत्युक्तौ नैष दोषः, सः अध्यक्षे इति अध्यक्षस्यापि अन्तराले उपसङ्ख्यानात्। अत्र इदमेव योजना कर्तव्या। तत्र किमस्ति? प्राणस्तेजसि तेजः परस्यां देवतायाम् इति वर्तते खलु। तत्र प्राणः जीवे इति मध्ये जीवस्य अन्वयः अध्याहारः कर्तव्यः। प्राणस्तेजसि तेजः परस्यां देवतायाम् इति न वक्तव्यं। प्राणः जीवे, प्राणोपाधिकस्य जीवस्य तेजसि इति अन्वयः कर्तव्यः। अत एव प्रथमसूत्रे किमुक्तं? प्राणः देहेन्द्रियपञ्जराध्यक्षे जीवे लयं प्राप्नोति इत्युक्त्वा तदनन्तरं प्राणोपाधिकस्य तस्य जीवस्य तेजसि नाम तेजः प्रधानेषु पञ्चसूक्ष्मभूतेषु स्थितिः अवस्थानम् इत्युक्तं। सम्यक्। अत एव तत्र अध्यक्षस्यापि अन्तराले उपसङ्ख्यानात्, उपसङ्ख्यातत्वात्, पूर्वसूत्रे उपसङ्ख्यातत्वात्। योऽपि हि सुघ्नात् मथुरां गत्वा मथुरायाः पाटलिपुत्रं व्रजति, सोऽपि सृघ्नात् पाटलिपुत्रं याति इति शक्यते वक्तुं। भवतु सृघ्नदेशात् प्रथमतः कुत्र गतवान्? सः मथुरां गतवान्, मथुरायाः पाटलिपुत्रं गतवान्। इदानीं मया किमुच्यते? अयं सृघ्नदेशात् साक्षात् पाटलिपुत्रम् आगतवान् इति। चिन्ता नास्ति, तथा वक्तुं शक्यते। मध्ये ग्रामान्तरं गत्वा आगच्छति चेदपि चिन्ता नास्ति। इदानीं कदाचित् मया डैरेक्ट् मैसूरुतः कल्कत्ता फ्लैट् कृतं, किन्तु फ्लैट् डैरेक्ट् फ्लैट् नास्ति, अतः कनेक्षन् फ्लैट् मध्ये मैसूरुतः चेन्नै गत्वा चेन्नैतः कल्कत्ता आगच्छति इति चिन्तयतु। इदानीं किं भवति? मया कुतः आगतम् इति केनचित् पृष्टं चेत् मैसूरुतः आगतवान् इत्येव वदामि। मैसूरुतः चेन्नै गत्वा चेन्नैतः आगतवान् इति न वदामि खलु। तद्वदेव प्राणः जीवे जीवस्य नाम प्राणोपाधिकस्य जीवस्य तेजसि इत्यपेक्षया श्रुतिः साक्षात् एवम् उक्तवती प्राणः तेजसि इति। अवगतम्? तथा अत्र डैरेक्ट् उक्तवती श्रुतिः इति। पाटलिपुत्रं व्रजति इति, सोऽपि सृघ्नात् पाटलिपुत्रं याति इति शक्यते वदितुं। तस्मात् प्राणस्तेजसि इति प्राणसम्पृक्तस्य अध्यक्षस्यैव एतत् तेजस्सहचरितेषु भूतेषु अवस्थानम् इति अत्र निर्णयः कृतः। एकं निमेषम्, इदानीम् आगच्छामि। अग्रिमसूत्रे गच्छामः। कथं तेजस्सहचरितेषु भूतेषु उच्यते यावता एकमेव तेजः श्रूयते प्राणस्तेजसि इति। सत्यं, श्रुतौ कथमस्ति? प्राणस्तेजसि इति वर्तते। अस्माभिः कथं व्याख्यानं कृतं? प्राणः तेजस्सहचरितेषु भूतेषु इति व्याख्यातम्।
तत् कथं वक्तुं शक्यते इत्युक्तौ नैकस्मिन् दर्शयतो हि इति अग्रिमं सूत्रम्। न एकस्मिन्नेव तेजसि शरीरान्तरप्रेप्सा वेलायां जीवः अवतिष्ठते कार्यस्य शरीरस्य अनेकात्मकत्वदर्शनात्। भवतु अत्र तेजसि गच्छति इति कुतः वक्तव्यम् इत्युक्तौ नूतनदेहस्य बीजभूतत्वात् तेजसः इति वक्तव्यम्। किन्तु नूतनदेहारम्भकं केवलं तेज एव न भवति खलु, शरीरस्य पाञ्चभौतिकत्वात् पञ्चानां भूतानाम् अपेक्षा वर्तते। तर्हि एकस्मिन्नेव तेजसि इति वक्तुं नास्ति, वक्तुं न शक्यते। तदेव पश्यतु, न एकस्मिन्नेव तेजसि शरीरान्तरप्रेप्सावेलायां जीवः अवतिष्ठते कार्यस्य शरीरस्य अनेकात्मकत्वदर्शनात्। अनेकात्मकत्वं नाम पाञ्चभौतिकत्वदर्शनात् इति दर्शयतश्च एतमर्थं प्रश्नप्रतिवचने प्रश्नप्रतिवचन छान्दोग्ये एवं वर्तते। आपः पुरुषवचसः इति तद्व्याख्यातं त्र्यात्मकत्वात् भूयस्त्वादिति भवति। इतः पूर्वम् आगतं तत्र छान्दोग्ये पञ्चाग्निविद्या इति वर्तते। पञ्चाग्निविद्यायां तत्र प्रश्नप्रतिवचनप्रवाहः अस्ति। कथम् आपः पुरुषवचसो भवन्ति इति, पञ्चम्याम् आहुतायां कथम् आपः पुरुषवचसो भवन्ति इति कथञ्चित् तत्र प्रश्नः वर्तते। तत्र सारं वदामि, तात्पर्यं किमस्ति इति। तत्र पञ्च अग्निविशेषाः उक्ताः। पञ्च अग्निषु पञ्च आहूतयः उक्ताः। एवं पञ्च अग्निषु पञ्च आहुतिक्रमेण पञ्चमाहुतौ नाम पञ्चमाहुत्यनन्तरम् आपः पुरुषवचसः भवन्ति इति तत्र पञ्चाग्निविद्या उक्ता। पञ्चाग्निविद्या श्रुतं वा पूर्वम्, इतः पूर्वं कदाचित् न श्रुतं चेत् श्रुतं वा? अपेक्षा अस्ति वा इदानीं तत्र पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति? अग्रे गच्छामि, स्मरणे नास्ति महोदय। भवतु, एकवारं स्मारयित्वा अग्रे गच्छामि। तत्र किमपि नास्ति। इदानीम् अत्र ज्योतिष्टोमादि स्वर्गार्थं कर्म कृत्वा यदा यजमानः मृतो भवति तदा किं भवति? असौ स्वर्गाय लोकाय स्वाहा इति मन्त्रोच्चारणपूर्वकं तस्य शरीरदाहादिकं कुर्वन्ति ऋत्विजः। इदानीं सः एतावत् नाम जीवनकाले यद्यत् आचरितवान् ज्योतिष्टोमादि यागादिकं सर्वं, तत् सर्वमपि अपूर्वरूपेण तस्य आत्मनि तिष्ठति। इदानीं यद्यत् आहुतिरूपेण दत्तं सोमलतादिकं तत्सर्वमपि अब्रूपम् इति कृत्वा, अप् इत्युक्तौ जलरूपम् इति कृत्वा अस्य अब्रूपत्वमेव उच्यते आपः इति। भवतु, एवञ्च अपूर्वविशिष्टः अयं जीवः, नाम यः ज्योतिष्टोम यागं कृतवान् सः जीवः प्रथमतः स्वर्गलोकरूपे अग्नौ सः हुतो भवति। अपूर्वविशिष्टः जीवः स्वर्गलोके अग्नौ हुतो भवति इति प्रथमाहुतिः। नाम तत्र अम्मयं शरीरम् इत्युच्यते। अप्मयम् अब्रूपं दैवशरीरं तत्र आगच्छति। तदा दैवभोगान् तदुचितान् अनुभवति। यदा तस्य आर्जितं कर्म सर्वमपि नश्यति तदा सः ततः आगत्य आकाशे पतति। आकाशे द्वितीय अग्नौ तस्य शरीरस्य आहुतिरूपेण पतनं तथा आगच्छति। द्वितीयाग्नौ आहुतिः सञ्जाता, नाम मेघादिषु जलरूपेण गच्छति इत्युच्यते। तदा मेघादिषु जलरूपेण यदा गच्छति तदा वृष्टिरूपेण भूमौ पतति खलु पुनः। तदा भूमौ तृतीयाग्नौ आहुतिः इति चिन्तनीयम्। तदनन्तरं तत्र धान्यादिरूपेण भूमौ आगच्छति सः पुनः, नाम व्रीह्यादिषु सः गच्छति, प्रविश्य तत्र स्थितो भवति। नाम तस्य शरीरं न लब्धम् एतावता, तथा संयुक्तो भवति। इदानीं कश्चन पुरुषः यदा भुनक्ति तदा चतुर्थाहुतिः नाम भोजनरूपेण
धान्यादिकं यदा अन्तः गच्छति पुरुषाग्नौ चतुर्थे अग्नौ चतुर्थाहुतिः चतुर्थाहुत्यनन्तरं रेतोरूपेण योषिति स्त्रियाम् आहुतिः एवं पञ्चमाहुत्यनन्तरं सः इदं किमस्ति अयं नाम पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति एतावत् पर्यन्तं सर्वम् अम्मयं वर्तते अब्रूपं वर्तते जलमयम् एवञ्च जलरूपं तत् सर्वं पञ्चमाहुतौ किं भवति किञ्चित् पुरुषवचसो भवन्ति आपः पुरुषवचसो भवन्ति इति तत्र श्रुतौ वर्तते पञ्चाग्निविद्या वस्तुतः इदं सर्वमपि उपासनार्थं तत्र अस्माकं जन्मक्रमः यः वर्तते मरणप्रभृति पुनः जन्मक्रमः इदं सर्वमपि अग्नौ आहुतिरूपम् इति यः ध्यानं करोति तस्य ब्रह्मलोकप्राप्तिः इति वर्तते तत्र फलम् उपासनापरं तत् सर्वं वर्तते अत्र विचारः कः इत्युक्तौ सर्वत्रापि आपः पुरुषवचसो भवन्ति इत्युक्तं नाम अपां नाम केवल जलस्यैव पुरुषाकारत्वं नाम शरीरारम्भकत्वं तत्र उक्तमिति भाति इदं सम्भवति वा इति विचिन्त्य तथा नास्ति शरीरे पञ्चानामपि भूतानां कार्यदर्शनात् नाम पञ्चभूतानां कार्यं दृश्यते अतः पाञ्चभौतिकत्वं वक्तव्यं पाञ्चभौतिकत्वात् केवलम् अपामेव कार्यं जलस्यैव कार्यम् इति वक्तुं न शक्यते तत्र केवलम् अपां बहुलत्वात् अपां बाहुल्यं वर्तते इत्येतावन्मात्रेण श्रुतौ अप्शब्दस्य ग्रहणं वर्तते एवञ्च आपः पुरुषवचसो भवन्ति इत्यत्र अप्शब्देन पञ्चानामपि भूतानां ग्रहणं कर्तुं शक्यते इति पूर्वं निरूपितम् एकत्र अधिकरणे त्रयात्मकत्वात् भूयस्त्वादिति तत्र निरूपितम् इदानीं तदृष्टान्तेन प्रकृते वदन्ति तत्र अप्शब्दस्य पञ्चभूतात्मकत्वं यथा पञ्चभूतपरत्वं यथा प्रतिपादितं तद्वत् प्रकृतेऽपि तेजश्शब्दस्यापि पञ्चभूतपरत्वं वक्तव्यमेव कुतः पञ्चानामपि भूतानां कार्याणि अस्मिन् शरीरे दृश्यन्ते अतः नैकस्मिन् एकस्मिन्नेव भूते इदं कार्यं नोत्पद्यते पञ्चानामपि भूतानाम् अपेक्षा वर्तते इति कृत्वा पञ्चभूतग्रहणं कर्तव्यमेव भवति अवगतं खलु नाम एकत्र नाम अधिकरणान्तरे यदुक्तं तस्य दृष्टान्तत्वेन स्वीकृत्य अत्र निर्णयः कृतः तत्र अप्शब्दस्य यथा पञ्चभूतपरत्वम् उक्तं तद्वदेव प्रकृतेऽपि तेजश्शब्दस्य पञ्चभूतपरत्वं वक्तव्यम् इति अवगतम् अयं विषयः अवगतः आचार्य भवतु त्रयात्मकत्वात् भूयस्त्वादिति पूर्वमेव निरूपितम् इति एते वदन्ति श्रुतिस्मृति च एतमर्थं दर्शयतः श्रुतिः स्मृति च दर्शयतः कथं दर्शयतः श्रुतिः पृथिवीमयः आपोमयः वायुमयः आकाशमयः तेजोमयः इत्याद्याः तत्र किमुच्यते अयं नाम अयं देहः पृथिवीमयः आपोमयः वायुमयः आकाशमयः तेजोमयः इति पञ्चभूतमयत्वं विकारत्वम् उक्तम् अतः केवलं तेजसः एव ग्रहणम् अत्र न युज्यते स्मृतिरपि अन्व्यो मात्रा अविनाशिन्यः दशार्धानां तु या स्मृताः ताभिः सार्धमिदं सर्वं सम्भवत्यनुपूर्वशः अन्व्यः मात्राः अविनाशिन्यः दशार्धानां तु या स्मृताः नाम दशार्धाः इत्युक्तौ दशस्य अर्धाः पञ्च नाम पञ्चभूतानाम् अन्व्यः अणुरूपाः अन्व्यः ताभिः अणुभिः सार्धम् इदं सर्वं नाम शरीरमारभ्य इदं सर्वोऽपि लोकः पञ्चभूतारब्धम् इति तत्र निर्णयः क्रियते एवञ्च शरीरस्यापि तत्र पाञ्चभौतिकत्वम् उक्तमेव केवलं बाह्यप्रपञ्चस्य नास्ति शरीरस्यापि पाञ्चभौतिकत्वम् अनेन उक्तम् अनया स्मृत्या उक्तम् इति ननु च उपसंहृतेषु वागादिषु करणेषु शरीरान्तर प्रेप्सा वेलायां
क्वायं तदा पुरुषो भवति इत्युपक्रम्य श्रुत्यन्तरं कर्माश्रयितां निरूपयति। तौहयदूचतुः कर्महैव तदूचतुः अथः यत् प्रशंसतुः कर्महैव तत् प्रशंसतुः इति भवतु। अत्र मध्ये कश्चन आगत्य आत्मानं मेधाविनं सम्भाव्य पृच्छति। नाम बृहदारण्यके एकः विचारः आगच्छति। तत्र याज्ञवल्क्यं प्रश्नाः पृच्छन्ति। कथादिकं सर्वं ज्ञायते खलु। तत्र कथा मध्ये अयं विचारः आगच्छति। भवतु सर्वे आगत्य प्रश्नाः पृच्छन्ति याज्ञवल्क्यं। मध्ये कश्चन प्रश्नं पृच्छति एवं। नाम यदा अयं जीवः यदा मृतो भवति क्वायं तदा पुरुषो भवति, कुत्र भवति सः पुरुषः इत्यादिकं क्वायं तदा पुरुषो भवति इति सः पृच्छति। तदा याज्ञवल्क्यः नाम सर्वेषां सविधे अयं विचारः अयं विषयः न विचारणीयः, तत्र पार्श्वे गत्वा विचारयामः एकान्ते इति हस्तं स्वीकृत्य तत्र गत्वा तौह यदूचतुः कर्महैव तदूचतुः अथः यत् प्रशंसतुः कर्महैव तत् प्रशंसतुः। नाम अत्र कारणं किं, नाम कुत्र भवति इत्युक्तौ कर्मैव आश्रित्य भवति इति प्रथमतः तत्र निर्धार्यते। अवगतं? नाम कर्मैव आश्रित्य, नाम मरणकाले अयं जीवः कर्म एव आश्रित्य, नाम कर्मवृन्दमेव आश्रित्य तिष्ठति इति उक्त्वा निर्णयं कृत्वा तत् तं कर्मवृन्दमेव प्रशंसां कुर्वन्ति। भवतु। नाम अनेन किम् अवगम्यते, पञ्चभूतेषु आश्रितः न भवति। मरणकाले पञ्चभूताश्रितो भवति इति एतावत्पर्यन्तम् उक्तं खलु। किन्तु बृहदारण्यके तु जीवः मरणकाले कर्माश्रितो भवति इत्युच्यते। अनयोः कथम् अन्वयः कर्तव्यः इति मध्ये आगत्य कश्चन प्रश्नं करोति। तत्र समाधानम् अत्रोच्यते। तत्र कर्मप्रयुक्तस्य ग्रहातिग्रहसम्यकस्य इन्द्रियविषयात्मकस्य बन्धनस्य प्रवृत्तिरिति कर्माश्रयिता उक्ता। इह पुनः भूतोपादानात् देहान्तरोत्पत्तिः इति भूताश्रयत्वम् उक्तम्। प्रशंसाशब्दादपि तत्र प्राधान्यमात्रं कर्मणः दर्शितं, न तु आश्रयान्तरं निवारितं, तस्मादविरोधः। अत्र ज्ञातव्यं, कर्माश्रितः जीवो भवति इत्युक्तौ आश्रयशब्दः बह्वर्थकः खलु। इदानीं अयं गुरुम् आश्रित्य तिष्ठति इत्युक्तौ नाम गुरुम् अधिकरणवत् स्थापयित्वा तस्य शिरः उपरि गत्वा तिष्ठति इति वा? गुरुम् आश्रित्य इत्युक्तौ गुरुः अधिकरणम् इति न खलु अर्थः। नाम अस्य तथा खलु। एवमेव कर्म आश्रित्य तिष्ठति इत्युक्तौ कर्मणः उपरि तिष्ठति इति नार्थः, अपि तु बन्धनस्य, नाम देहात् देहान्तरप्राप्तिः इत्युक्तौ बन्धनमेव। तत्र ग्रहातिग्रहविषयः आगच्छति। नाम एते इन्द्रियसमूहः ग्रहः इति, इन्द्रियाणि ग्रहाः इति, इन्द्रियविषयाः अतिग्रहाः इति, ग्रहातिग्रहैः अस्य बन्धनं भवति इति विषयः तत्र प्रस्तुतः। तस्मिन् विषये तत्र बन्धकं किम् इति जिज्ञासा आगता। बन्धकं किम् इति विचारे सति कर्मैव बन्धकम् इति तत्र निर्णयं कृत्वा कर्मणः प्रशंसां कृतवन्तः। तदर्थत्वेन नाम तादृशरीत्या आश्रितत्वं कर्माश्रितत्वम् उक्तं। नाम कर्म आश्रित्य अयं देहान्तरं प्राप्नोति। नाम यादृशं कर्म भवति तस्य तादृशं देहं प्राप्नोति खलु। यादृशं कर्म तादृशमेव देहं प्राप्नोति इति तत्र अर्थः। कर्माश्रितः सः भवति इति। अत्र तु नूतनदेहारम्भकानि कानि इति विचिन्त्य पञ्चभूतानामेव नूतनदेहारम्भकत्वात् तदाश्रितत्वं जीवस्य इत्युच्यते। अतः अत्र परस्परविरोधः कोऽपि नास्ति इति। तदेव अत्र इह पुनः तत्र पश्यतु। तत्र कर्मप्रयुक्तस्य ग्रहातिग्रहसंयोगस्य इन्द्रियविषयात्मकस्य बन्धनस्य प्रवृत्तिः इति कर्माश्रयता उक्ता। इह पुनः
भूतोपादानात् देहान्तरोत्पत्तिः इति भूताश्रयत्वम् उक्तम्। प्रशंसा शब्दात् अपि तत्र प्राधान्यमात्रं कर्मणः प्रदर्शितं। बन्धने कर्मणः प्राधान्यं प्रशंसा शब्दात् अवगम्यते। अतः तत्र आश्रयान्तरस्य निराकरणं किमपि नास्ति। नाम तौह यदूचतुः कर्महैव तदूचतुः, कर्मैव आश्रयः इत्युक्तौ आश्रयान्तरं नास्ति इति एवकारार्थो नास्ति, किन्तु कर्मैव प्रधानं, बन्धकत्वे कर्मैव प्रधानम् इति। एवञ्च अन्ततो गत्वा किमागतं, प्राणस्य जीवेलयः, प्राणस्य जीवेलयो नाम प्राणः जीवप्रधानः अवतिष्ठते। नाम जीवः प्राणोपाधिकः सः तदा भवति, केवलं प्राणोपाधिकस्तिष्ठति, सः प्राणोपाधिकः जीवः तेजसि नाम तेजः प्रधानेषु पंचभूतेषु स्थितिं प्राप्नोति। नाम पंचसूक्ष्मभूतान्यपि जीवस्य उपाधिभूतानि भवन्ति इति तत्र निर्णयः आगतः। भवतु। नाम किमपि नास्ति। इदानीं यदा गृहात् गृहान्तरं गच्छति तदा किं करोति गृहस्वामी, यद्यदपेक्षते तत्सर्वं ट्राक्टर् मध्ये वा लारी मध्ये वा स्थापयित्वा नूतनगृहार्थं नयति खलु। तद्वदेव अयमपि जीवः किं करोति, सर्वमपि प्राणे लयं कृत्वा, सर्वमपि प्राणे लयं कृत्वा, प्राणे लयम् इत्युक्तौ प्राणेन सह सर्वाण्यपि इन्द्रियादीनि आत्मन्येव संस्थाप्य पुनः सोपि पंचसूक्ष्मभूतेषु स्थित्वा इदं सर्वं सर्वां सामग्रीं स्वभुजे संस्थाप्य देहान्तरं प्राप्तुं गच्छति। नाम तत्र यद्यदपेक्षते तत्सर्वं स्वीकृत्य गच्छति इत्यभिप्रायः। आसुत्र्युपक्रमाधिकरणम्। भवतु। अल्पमस्ति अधिकरणम् इदं समयः समाप्तः इति मन्ये। भवतु, यावत् शक्यते तावत् पश्यामः। समाना चासृत्युपक्रमात् अमृतत्वं चानुपोष्य। सेयमुत्क्रान्तिः किं विद्वदविदुषोः समाना किं वा विशेषवती इति विषयानानां विशेषवती इति तावत् प्राप्तम्। भूताश्रय विशिष्टा एषा। पुनर्भवाय च भूतान्याश्रयन्ते न च विदुषः पुनर्भवः सम्भवति अमृतत्वं हि विद्वान् अश्नुते इति स्थितिः। तस्मात् अविदुषः एव एषा उत्क्रान्तिः। भवतु। अत्र पूर्वमेव उक्तं विद्वान् इत्युक्तौ उपासकः इत्यर्थः, अविद्वान् इत्युक्तौ केवलकर्मी इत्यर्थः। इदानीं चर्चा अस्ति विदुषः अविदुषः नाम उपासकस्य कर्मिणः उभयोरपि उत्क्रान्तिः समाना अस्ति वा भिन्ना अस्ति वा, भिन्ना भवति वा इति विचारे सति तत्र पूर्वपक्षे एवं वदति, इदानीं यः उपासकः भवति सः इतः ब्रह्मलोकं गत्वा पुनः नागच्छति, न पुनरावर्तते इति अस्ति खलु। न स पुनरावर्तते इति छान्दोग्ये वर्तते। अत्रापि अन्तिमं सूत्रं वर्तते अनावृत्तिशब्दात् इति अन्तिमं सूत्रं, तस्य आवृत्तिर्नास्ति उपासकस्य। एवञ्च आवृत्तिराहित्ये सति तस्य पञ्चभूतानाम् अपेक्षा नास्ति, पुनर्भवाय पञ्चभूतानाम् अपेक्षा, पुनः शरीरग्रहणं नास्ति, अतः अमृतत्वाय सः गच्छति, अतः तस्य भूतानाम् अपेक्षा नास्ति। कर्मिणस्तु पुनर्भवः वर्तते, शरीरान्तरापेक्षा वर्तते इति कृत्वा तस्य पञ्चभूतानाम् अपेक्षा इति वैलक्षण्यम् अस्ति स्वरूपे इति पूर्वपक्षे सति तत्र अमृतत्वं विद्वान् अश्नुते इति स्थितिः। तस्माद् अविदुषः एव एषा उत्क्रान्तिः। भवतु, एतावत्पर्यन्तम् इतोपि न सञ्जातं, पूर्वपक्षः एव चलति। पूर्वपक्षिणाम् उपरि पुनः शङ्का, ननु
विद्याप्रकरणे समाम्नानात् विदुषः एव एषा भवेत्। इदानीं उत्क्रान्तिः कुत्र उक्ता? विद्याप्रकरणे उक्ता। विद्याप्रकरणोक्तत्वात् कर्मिणः नैव स्यात्, विदुषः एव स्यात्। न स्वापादिवत् यथा प्राप्तानुकीर्तनात्। यथा हि यत्रैतत् पुरुषस्वपिति नाम अशिष्यति नाम पिपासति नाम इति च सर्वप्राणिसाधारणाः एव स्वापादयः अनुकीर्त्यन्ते। विद्याप्रकरणेपि प्रतिपिपादयिषित वस्तु प्रतिपादन अनुगुण्येन न तु विदुषः विशेषवन्तः विधित्स्यन्ते। भवतु तत्र समाधानं किं? वस्तुतः छान्दोग्ये षष्ठाध्याये सर्वं किमस्ति? आत्मतत्त्वप्रकरणम्। प्रकरणावसरे आत्मतत्त्वनिरूपणावसरे तत्र किमुक्तं? यत्रैतत् पुरुषः स्वपिति नाम भवति इति स्वपिति नाम निर्वचनं कृतम्। आत्मतत्त्वकथनवेलायां स्वपिति नाम निर्वचनं कुतः? एवमेव अशिष्यति नाम पिपासति नाम इति बहूनां नामानां निर्वचनं कृतं। तेषाम् अपेक्षा नास्ति वस्तुतः, किन्तु यद् वक्तव्यं प्रतिपिपित्सितं यद् वर्तते तदानुगुण्येन प्रतिपित्सितानुगुण्येन इदं सर्वं कथितम्। अवगतम् इति। सर्वप्राणिसाधारणाः एव स्वापादयः अनुकीर्त्यन्ते। विद्याप्रकरणेऽपि प्रतिपिपादयिषित वस्तुप्रतिपादन अनुगुण्येन यद्विवक्षितं तदानुगुण्येन सर्वप्राणिसाधारणस्वापादयः कीर्तिताः। एवमेव प्रकृतेऽपि विद्याप्रकरणेऽपि सर्वप्राणिसाधारण उत्क्रान्तिः विवक्षितार्थानुगुण्येन कथिता इति वक्तुं शक्यते। एवम् इयमपि उत्क्रान्तिः महाजनगता एव अनुकीर्त्यते। यस्यां परस्यां देवतायां पुरुषस्य प्रयतः तेजस् सम्पद्यते स आत्मा तत्त्वमसि इत्येतत् प्रतिपादयितुम्। अत्रापि इदमपि छान्दोग्य षष्ठाध्याये एव वर्तते। इदमपि किमस्ति? मनः प्राणे प्राणस्तेजसि तेजः परस्यां देवतायां तत्त्वम स आत्मा तत्त्वमसि श्वेतकेतो। यस्यां परस्यां देवतायां सर्वेषां लयः मरणवेलायां भवति स आत्मा तत्त्वमसि इति आत्मतत्त्वनिरूपण तदानुगुण्येन इदं सर्वम् उक्तम्। प्रतिषिद्धा च एषा विदुषः न तस्य प्राणा उत्क्रामन्ति इति तस्मात् अविदुषः एव एषा इति। एवञ्च अन्ततो गत्वा पूर्वपक्षी किं वदति इत्युक्तौ न तस्य प्राणा उत्क्रामन्ति, तस्य विदुषः नाम उपासकस्य प्राणाः नैव उत्क्रामन्ति, प्राणोत्क्रमणं नास्ति, नाम उत्क्रान्तिरेव नास्ति इत्युक्तम्। एवञ्च विदुषः उत्क्रान्तिरेव नास्ति इति प्रतिषिद्धत्वात् केवलं कर्मिणामेव इयम् उत्क्रान्तिः, विदुषः नाम उपासकस्य इयम् उत्क्रान्तिर्नास्ति इति पूर्वपक्षे प्राप्ते तत्र सिद्धान्तः वक्तव्यः। भवतु श्वः पश्यामः सिद्धान्तम्, अद्य अत्र स्थापयामः। अयं पूर्वपक्षः अवगतो वा? आमाचार्य अवगतः। भवतु श्वः अस्ति वा पाठः मध्याह्ने? आं, श्वः 3:00 त्रिवादनात् कुर्मः, 3:00 चतुर्वादनं नाम 3:10 तथा। अस्तु अस्तु आचार्य, नमो नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्।
सारदां प्रणमाम्यहम्।